प्रसीद सदया माधुर्यमूर्ते शिवे प्रेमानुरागरञ्जितपदे वात्सल्यदीप्ते भ्रामरी नामरूपे श्रीशैलनाथ दयिते तव सुप्रभातम्। तव सुप्रभातमरविन्दलोचने महाद्भुत भ्रामरी नामयुक्ते महामते सर्वजनपूजितपदे श्रीशैलनाथ दयिते दयानिधे। सप्तर्षिगणाः समुपास्य सन्ध्याम् आकाशसिन्धुकमलानि मनोहराणि आदाय तव चरणयुगमर्चयितुं प्रपन्नाः श्रीशैलक्षेत्रमूर्ते तव सुप्रभातम्। गायन्ति विबुधाः तव नाम स्तोत्रम्।